ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्रीजगन्नाथ मद्गुरु श्रीजगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। जङ्दारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरणमिदं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवरं जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलादिनाथम्। श्रीमद्भागवत महापुराण तृतीय स्कंध चतुर्विंशोऽध्यायः। श्री कपिलदेवं का जन्म। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरुर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुका। मैत्रेयोवाच निर्वेदवादिनमेवं मनोर्दुरितरं मुनि दयाळु शालिनीमाह शुक्लाभिव्याहृतं स्मरन्। ऋषिरुवाच माखीदो राजपुत्रीत्वम् आत्मानं प्रत्यनिन्दिते भगवांस्ते क्षरो गर्भम् अदुरात् सम्प्रतस्यते। धृतव्रतासि भद्रं ते दमेन नियमेन च तपो द्रविणदानेश्च श्रद्धया चे स्तरं भज। स त्वयाराधितः शुक्लो वितन्वन्मामकं जस क्षेत्ता ते हृदयग्रन्थि मोदर्यो ब्रह्मभावनः। मैत्रेयोवाच देवहूत्यपि सन्देशं गौरवेण प्रजापते सम्यक् श्रद्धाय पुरुषं कुटस्थं भजद्गुरुं। तस्यां बहुतिथे काले भगवान् मधुसूदन कार्दमं बीर्यमापन्नो यज्ञग्निरिव दारुणी। अवादन्तदा व्योम्नि बादित्राणि घना घना गायन्ति तं स्म गन्धर्वा नृत्यन्तप्सरसो मुदा। ते तु सुमनसो दिव्या खेचरैरपवर्जिता प्रसेतुश्च दिशः सर्वा अंहांसि च मनांसि च। तत्कर्दमाश्रमपदं
सरस्वत्या परिष्कृतं स्वयंभू शाकमृषिभिर्मरीच्यादिभिरभ्ययात् भगवन्तं परं ब्रह्म सत्त्वेन सेन शत्रुवन् तत्त्वसङ्ख्यानविज्ञप्तैः जातं विद्वानजः स्वराट् सभाजयन् विशुद्धेन चेतसा तच्चिकीर्षितं प्रहृष्यमाणैरशुभिः कर्दमं चेदम् अभ्युदात् ब्रह्मोवाच त्वया मे पतितिस्तात कल्पिता निर्बलीकतः जन्मे सञ्जगृहे वाक्यं भवानानन्दमानयन् एतवत्यैव शुश्रूषा कार्या पितरिपुत्रकैः बाढमृत्युनुमन्येत गौरवेण गुरोर्वच इमा दुहितरः सभ्य तव वत्स सुमध्यमा स्वर्गम् एतं प्रभावै शैर्बृहन्ति अनेकधा अतस्त्वं ऋषिमुखेभ्यो यथाशीलं यथा रुचि आत्मजा परिदेह्यद्य विस्तृणीः जसो भुवि वेदाहमाद्यं पुरुषम् अवतीर्णं स्वमायया भूतानां सेवधिं देहं बिभ्राणं कपिलं मुने ज्ञानविज्ञानयोगेन कर्मणामुद्धरन् जटा हिरण्यकेश पद्माख्य पद्ममुद्रा पदाम्बुज एष मानविते गर्भं प्रविष्ट कैटभारदनः अभिदास्यं स्वग्रन्थिं छित्त्वा गां विचरिष्यति अयं सिद्धगणाधीश साङ्ख्याचार्यैः सुसम्मतः लोके कपिल इत्याख्यान् गन्ता ते कीर्तिवर्धनः मैत्रेय उवाच तावाश्वस्य जगत्स्रष्टा कुमारैः सह नारदः हंसो हंसेन जानेन त्रिधाम परमं जजौ गते शतधृतौ क्षत्तः कर्दमस्तेन चोदितः यथोदितं स्वदुहितृ प्रादाद्विश्वसृजां ततः मरीचये कलां प्रादान् अनसूयामथात्रये श्रद्धाम् अङ्गिरसे जच्चत् पुलस्त्याय हविर्भुवम् पुलहाय गतिं युक्तां क्रतवे च क्रियां सतीं ख्यातिं च भृगवे चच्चत् वसिष्ठायाप्यरुन्धतीम् अथर्वणे अददाच्छन्तीं जयायज्ञो वितन्यते विप्रसभान् कृतोद्वाहान् सदारान् समलाळयत् ततस्त ऋषयः क्षत्तः कृतदारा निमन्त्रितं प्रातिष्ठन्नन्दिमापन्नः स्वं स्वमाश्रममण्डलं स च अवतीर्णं त्रियुगम् आज्ञाय विविधर्षभं विविक्त उपसङ्गम्य प्रणम्य समभाषतः अहो पापच्यमानानां निरवेश्वरमङ्गलैः कालेन भूयसा नूनं प्रसिद्धन्ति देवताः बहुजन्मविपक्वेन सम्यक् योगसमाधिना द्रष्टुं यतन्ते ततयः शून्यागारेषु यत्पदम् स एव भगवानोऽद्य हेळनं न गणजनः गृहेषु जातो ग्राम्याणां जह्वानां पक्वपोषणम् स्वीयं वाक्यमृतं कर्तुम् अवतीर्णोऽसि मे गृहे चिकीर्षुर्भगवान् ज्ञानं भक्तानां मानवर्धना तान्येव ते अभिरूपाणि रूपाणि भगवन्तव जानी जानी च रोचन्ते स्वजानां नामरूपिणः तां सुरभिस्तत्र बुभुत्सयाद्धा सदाभिवादार्हणपादपीठम् ऐश्वर्यवैराग्यजशोपबोध वीर्यश्रियापूर्तम् अहं प्रपद्ये परं प्रधानं पुरुषं महान्तं कालं कविं त्रिवृतं लोकपालम् आत्मानुभूत्यानुगतप्रपञ्चं स्वच्छन्दशक्तिं कपिलं प्रपद्ये
आस्माभिपृच्छेद्य पतिं प्रजानां त्वयावतीर्णार्णपुत्ताप्तकामः परिव्रजत्पदं मिवांस्थितोऽहं चरिष्य त्वां हृदि जुन्दन् विशोकः। श्रीभगवानुवाच मया प्रोक्तं हि लोकस्य प्रमाणं सत्यलौकिके अथा जनी मया तुभ्यं जदवोचं मुने। एतन्मे जन्मलोकेऽस्मिन् मुख्यूणां दुराशयात् प्रसंख्या न्यायतत्त्वानां सम्मतायां प्रदर्शने। एष आत्मपथो व्यक्तो नष्टः कालेन भूयसा तं प्रवर्तयितुं देहम् इमं विद्धि मया वृतं। गच्छ कामं मया पृष्टो मयि सन्न्यस्तकर्मणा जित्वा सुदुर्जयं मृत्युम् अमृत्वा त्वायमां भज। मामात्मानं स्वयं ज्योतिः सर्वभूतगुहाशयम् आत्मन्येवात्मना भिक्खा विशोकभयमृच्छसि। मात्र आध्यात्मिकीं विद्यां समनिं सर्वकर्मणां वितरिष्ये यथा चासौ भयं जाताति तरिष्यति। मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापति दक्षिणीकृत्य तं प्रीतो वनमेव जगामः। व्रतं स आस्थितो मौनम् आत्मैकः शरणो मुनिः निस्सङ्गो व्यचरत्क्षोणम् अनरग्निनिकेतनः। मनोब्रह्मणि युञ्जानो यत्तत्सदसतः परं गुणावभासै विगुण एकभक्त्यानुभाविते। निरहं कृतिनिर्ममश्च निर्द्वन्द्वः समदृक् स्वदृक् प्रत्यक्प्रसन्तधीर्धरः प्रसन्तोर्मिरिवो दधि। वासुदेवे भगवती सर्वज्ञे प्रत्यगात्मनि परेण भक्तिभावेन लब्धात्मा मुक्तबन्धनः। आत्मानं सर्वभूतेषु भगवन्तम् अवस्थितम् अपश्यत् सर्वभूतानि भगवत्यपि चात्मनि। इच्छाद्वेषविहीनेन सर्वत्र समचेतसा भगवत् भक्तियुक्तेन प्राप्ता भागवती गतिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापीळेये चतुर्विंशोऽध्यायः। भीमे शाकिरणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोष न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।